ॐ क्रां क्रीं क्रों सः ॐ भूर्भुवः स्वः ॐ मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अङ्गारकोऽयमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकः महाभागः भगवन्भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृतयवः भयक्लेशमनस्तापः नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तो जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चशक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिं शरणं गतः ऋणदारिद्र्यदुःखेण शत्रूणां च भयाततः एभिर्द्वादशबहिर्श्लोकैर्यः स्तोतिं च धरासुतां महतीं श्रियमाप्नोति यपरो धनदो युवाः ॐ स्वः भुवः भुः ॐ सः क्रों क्रीं क्रां ओ